अद्य वयं वरिष्ठोपाध्याय कक्षायाः व्याकरणशास्त्रविषये हलन्तपुल्लिङ्गप्रकरणे दिव उत इति सूत्रं तस्य प्रयोगविषये पठिष्यामः। अस्माकम् अद्य सूत्रमस्ति दिव उत। सर्वे वदन्तु दिव उत। दिव इति षष्ठन्तं पदमस्ति। एङ्गः पदान्तादति इति सूत्रात् अस्मिन् सूत्रे पदान्तात् इति पदम् अनुवर्तते। पदान्तात् इति पदम् अनुवृत्य सप्तमी विभक्तौ परिवर्तते। पदान्ते इत्यर्थो भवति। अस्य सूत्रस्यार्थो भवति दिवो अन्तादेशः उकारं स्यात् पदान्ते। अत्र उत इत्यत्र प्रकरणमस्ति। अतः दिवो अन्तादेशः उकारः स्यात् पदान्ते। उदाहरणानि शुद्धुभ्यां शुद्धुभिः शुद्धुभ्यः शुद्धुषु। अस्तु शुद्धुभ्यां शोभनाः द्योः यस्मिन् सः सुदीव। सुदीव शब्दात् कृतधित् समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां कौतस्मौट् इत्यादिना सूत्रेण तृतीया चतुर्थी पंचमी विभक्तौ विभक्तिषु द्विवचने भ्यां प्रत्यये सुदीवभ्याम् इति जाते। सुदीवभ्याम् इति जाते। स्वादिष्ट सर्वनाम स्थाने इति सूत्रेण पदसंज्ञायां दिव उत। दिव उत। दिव उत इति सूत्रेण वकारस्य उतादेशे। वकारस्य स्थाने उतादेशे। वकारस्य स्थाने उतादेशे सुदि उ भ्याम इति जाते। इको यणचि इति सूत्रेण इकारस्य यणादेशे यकारे शुद्धुभ्याम् इति रूपं सिद्धम्। एवमेव शुद्धुभिः शुद्धुषु एवं प्रकारेण सुदीव शब्दस्य रूपाणि सिद्धन्ति। शुद्यौ सुदीवौ सुदीवः सुदीवं सुदीवौ सुदीवः सुदीवा शुद्धुभ्यां शुद्धुभिः शुद्धीवे शुद्धुभ्यां शुद्धुभ्यः शुद्धीवः शुद्धुभ्यां शुद्धुभ्यः शुद्धीवः शुद्धीवोः शुद्धीवां शुद्धीवी शुद्धीवोः शुद्धुषु हे शुद्धौ हे शुद्धीवौ हे शुद्धीवः। एवं प्रकारेण सुदीव शब्दस्य रूपाणि सिद्धन्ति इति वार्ताः। इदानीं चतुर्शब्दं पठामः। चतुर्शब्दात् तद्धित् समासाश्च। अत्र चतुर्शब्दः चतुर् संख्या विशिष्ट द्योतकः अस्ति। अतः बहुवचने एव अस्य रूपाणि प्रचलन्ति। चतुर्शब्दात् तद्धित् समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां सौजस्मोट् इत्यादिना सूत्रेण प्रथमा विभक्तौ बहुवचन विवक्षायां जस् प्रत्यये चतुर् धन जस् इति जाते। चतुरन् दुहो रामुदात्तः इति सूत्रेण आमागमे अनुबंध लोके
आमागमे अनुबंध लोपे चतु आ धन अस इति जाते इगो यणचि इति सूत्रेण उकारस्य स्थाने यणादेशे वकारे तत्वारस इति जाते सस्य ससदुषोरु इति सूत्रेण ऋत्वे अनुबंध लोपे सर्वसानियोर विसर्जनीयः इति सूत्रेण रेफस्य विसर्गे च कृते तत्वारः इति रूपं सिद्ध्यति। एवं प्रकारेण द्वितीया विभक्तौ बहुवचने चतुर्शब्दात् सस् प्रत्यये चतुर्सस् इति जाते लयसक्त्वा तद्धिते इति सूत्रेण सकारस्य संज्ञायां चतुरस् इति जाते वनसमये चतुरस् इति जाते सस्य ऋत्वे विसर्गे कृते चतुरः इति रूपं सिद्ध्यति। चत्वारः चतुरः चतुर्भ्याम चतुर्शब्दाभ्याम प्रत्यय चतुर्भ्याम चतुर्शब्दाभ्याम प्रत्यय सस्य ऋत्वे विसर्गे चतुर्भि चतुर्भ्य चतुर्नाम चतुर्णाम सूत्रमस्ति सर्वे पश्यन्तु षट् चतुर्भ्यश्च सर्वे वदन्तु षट् चतुर्भ्यश्च षट् चतुर्भ्यश्च षट् संज्ञकेभ्यः चतुरस्य परस्य आमोनुरागमः स्यात्। अस्मिन् सूत्रे आमी सर्वनाम्नः सुट् इति सूत्रात् आमी इत्यनुवर्तते। ह्रस्वनत्यापो नुट् इति सूत्रात् नुट् इत्यनुवर्तते। अतः सूत्रस्यार्थो भवति षट् संज्ञकेभ्यः येषां शब्दानां श्नान्ताः षट् इति सूत्रेण षट् संज्ञा भवति। अर्थात शान्ताः नान्ताश्च ये शब्दाः सन्ति तथा चतुर्शब्दस्य सकारान्तानां पुनः सकारान्तानां षट् संज्ञा श्नान्ताः षट् इति सूत्रेण भवति। श्नान्ताः षट् सकारान्ताः नकारान्ताश्च शब्दाः यन्नान्ताश्च शब्दाः षट् संज्ञकाः स्युः। अतः सूत्रस्य अर्थो भवति षट् संज्ञकेभ्यः चतुरश्च परस्य आमोनुरागमः स्यात्। अस्तु लोकलेखनं कुर्मः। चतुर्शब्दात् कृत्तद्धित समासाश्च इति सूत्रेण कृत्तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां पौरुषस्मोट् इत्यादिना सूत्रेण षष्ठी बहुवचन विवक्षायाम् आम प्रत्यये चतुर आम इति जाते। षट् चतुर्भ्यश्च षट् चतुर्भ्यश्च इति सूत्रेण नुडागमः
आमोनुरागमस्ति अतः आद्यन्तौ टकितौ इति नियमात् आमः पूर्वम् अनुरागमो विधीयते चतुर नुमागमो विधीयते अनुबन्ध लोके चतुर नुट नुटागमः न आम अनुबन्ध लोके चतुर नाम इति जाते चतुर नाम इति जाते चतुर नाम इति जाते रेफात् परं नकार अस्ति साक्षात् अतः रसाभ्यां नोणः समान पदे रसाभ्यां नोणः समान पदे इति सूत्रेण नस्यणत्वे चतुर नाम इति जाते अत्र अतः परं नकार रेफः अस्ति तदनन्तरं नकारः अस्ति अतः सूत्रमस्ति अस्माकं अचोरहाभ्यां द्वे अचोरहाभ्यां द्वे इति सूत्रेण विकल्पेन इति सूत्रेण विकल्पेन णकस्य द्वित्वे रस्य द्वित्वे जलतुम्बिका न्यायेन रेफस्योर्ध्वगमने जलतुम्बिका न्यायेन रेफस्योर्ध्वगमनम् इति नियमात् रेफस्योर्ध्वगमनं चतुर्णां विकल्पेन अस्ति अतः चतुर्णां यत्र णकारस्य द्वित्वं न भवति तत्र चतुर्णाम् इति रूपम् अपि सिद्ध्यति अस्तु इदानीम् अग्रे सरामः स्पष्टम् चतुर्षु चतुर्षु अत्र चतुर्शब्दात् यत्कचित् समासास्ते इति सूत्रेण प्रातिपदिकसंज्ञायां स्वौदस्मोर्थस्थाभ्यां विषमेभ्यां दशमसिभ्यां दशमसुताम्यो सुप् इति सूत्रेण सप्तमी विभक्तौ बहुवचन विभक्तायां सुप् प्रत्यये अनुबन्धलोपे चतुर चतुरसु इति जाते चतुर्षु इति जाते चतुर्षु इति जाते इदानीं चतुर्षु इति जातम् अत्र आदेशः प्रत्यययोः इति सूत्रेण सस्य मूर्धन्यादेशे सत्वे चतुर सु इति जाते अत्र खरवसानयोर्विसर्जन्यः खरवसानयोर्विसर्जन्यः इति सूत्रेण रेफस्य विसर्गे प्राप्ते भवन्तः पश्यन्तु अत्र रेफवर्णः अस्ति अग्रे सकारः अस्ति खर प्रत्ययस्थवर्णः वर्तते अतः खरवसानयोर्विसर्जन्यः इति सूत्रेण रेफस्य विसर्गे प्राप्ते इदानीं पश्यन्तु सूत्रमस्ति रोः सुपि सर्वे वदन्तु रोः सुपि सर्वे वदन्तु रोः सुपि
अत्र रोह इति षष्ठ्यन्तं पदं सुपि इति सप्तम्यन्तं पदम् अतः सूत्रस्यार्थो भवति पुनः खरवसान्यो विसर्जनीयः इति सूत्रात् विसर्जनीयः इत्यनुवर्तते। अतः सूत्रस्यार्थो भवति सप्तमी बहुवचने रोरेव विसर्जनीय। सप्तमी बहुवचने रोरेव विसर्जनीयः नान्यदेशस्य ऋत्वस्य यः रेफवर्णः भवति तस्यैव विसर्गे भवति। खरवसान्यो विसर्जनीय इति सूत्रेण अन्यरेफस्य विसर्गः न भवति। अत्र चतुर्शब्दे रेफवर्णः स्वतः सिद्धः वर्तते। अतः अत्र खरवसान लोह सुपि इति सूत्रेण तन्निषेधे खरवसान्यो विसर्जनीयः इति सूत्रेण रेफस्य विसर्गे प्राप्ते लोह सुपि इति सूत्रेण तन्निषेधे चतुर्षु इति जाते। अस्तु अचोरहाभ्यां द्वे इति सूत्रेण रेफस्य इति रेफात् परं यत् सकार अस्ति पश्यन्तु चतुर्शब्दे ऋकार अस्ति अच् अस्ति ततः परं रेफवर्णः अस्ति ततः परं सकार अस्ति। अतः अचोरहाभ्यां द्वे इति सूत्रेण विकल्पेन सकारस्य द्वित्वे प्राप्ते पठन्तु सूत्रं सरोचि सर्वे वदन्तु सरोचि शरः अचि इति पदच्छेदः सरः अचि इति पदच्छेदः अचि परे सरो न द्वेष्टः अचि परे सरो न द्वेष्टः इति सूत्रं कथयति। अच अव्यवहित पूर्वस्य सरः द्वित्वं न भवति। अत्र सकारात् परम् उकारः अस्ति अतः अच् अस्ति। अचः अव्यवहित पूर्ववर्णः सकारः सर अस्ति अतः सरोचि इति सूत्रेण तन्निषेधे गणतुम्बिका न्यायेन रेफश्चोर्ध्वगमनं चतुर्षु इति रूपं सिद्ध्यति। चत्वारः चतुरः चतुर्भिः चतुर्भ्यः चतुर्भ्यः चतुर्णां चतुर्षु इति स्पष्टम्। इदानीं प्रियचत्वाः क्रियाः चत्वारो यस्य इति बहुव्रीहि समासे प्रियचतुष्शब्दः भवति। प्रियचतुः प्रियाः चत्वारो यस्य इति विग्रहे बहुव्रीहि समासे प्रियचतुर्शब्दात् तद्धित समासस्य इति सूत्रेण प्रातिपदिक संज्ञायां
तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां बहुतस्मोट इत्यादिना सूत्रेण बहुतस्मोट इत्यादिना सूत्रेण सुप्रत्यये प्रिय चतुर सु इति जाते। प्रिय चतुर सु इति जाते। प्रिय चतुर सु इति जाते। चतुरन दूहो रामुदातः किमस्ति सूत्रमस्ति चतुरन दूहो रामुदातः। चतुरन दूहो रामुदातः इति सूत्रेण आगमे प्रिय चतु आर से इति जाति। प्रिय चतु आर से इति जाते। इको यणचि इति सूत्रात् इको यणचि इति सूत्रेण उकारस्य यणादेशे वकारे प्रियचत्वा से इति जाते। अस्तु हलन्याभ्यो दीर्घात् श्रुतिश्च पित्तं हल। हलन्याभ्यो दीर्घात् श्रुतिश्च पित्तं हल इति सूत्रेण अकृत् सकारस्य लोपे प्रियचत्वा इति जाते। खरवसानयोर्विसर्जन्यः इति सूत्रेण रेफस्य विसर्गे प्रियचत्वाः इति रूपं सिद्ध्यति। प्रियचत्वाः प्रियचत्वारौ प्रियचत्वारः प्रियचत्वारं प्रियचत्वारौ प्रियचतुरः। अस्तु प्रियचतुरा प्रियचतुर्भ्यां प्रियचतुर्भिः प्रियचतुरे प्रियचतुर्भ्यां प्रियचतुर्भ्यः प्रियचतुरः प्रियचतुर्भ्यां प्रियचतुर्भ्यः प्रियचतुरः प्रियचतुरो प्रियचतुरां। गौणत्वे नुट् नेष्यते। प्रियचतुरां। प्रियाः चत्वारो यस्य सः इति विग्रहे बहुव्रीहौ प्रियचतुर्शब्दात् तद्धित समासाश्च इति सूत्रेण तद्धित समासाश्च इति सूत्रेण प्रातिपदिक संज्ञायां बहुतस्मोट इत्यादिना सूत्रेण षष्ठी विभक्तौ बहुवचन विवक्षायाम् आम प्रत्यये प्रियचतुर आम इति जाते। अत्र गौणत्वे नुट् नेष्यते लिखितमस्ति स्पष्टमस्ति। अतः अत्र वर्णसम्मेलने प्रियचतुराम्। अस्तु स्पष्टम्।
इदानीं प्राधान्ये तु भवत्येव प्राधान्ये तु यत्र यत्र प्रधानता अस्ति चतुर्शब्दस्य तत्र तु भवति भवत्येव नुडागमे यथा परम चतुर्णाम परमाश्च ते चत्वारः इति विग्रहे परमाश्च ते चत्वारः इति विग्रहे परम चतुर्शब्द कर्मधारी समासस्य परम चतुर्शब्दात् आम प्रत्यये षष्ठी विभक्तं बहुवचने आम प्रत्यये परम चतुर आम इत्यवस्थायां षट् चतुर्भ्यश्च इति सूत्रेण नुडागमे परम नुडागमे कृते अनुबंधलोके नुडागमे अनुबंधलोके परम चतुर्नाम इति जाते दशाभ्यां नोणः समानपदे दशाभ्यां नोणः समानपदे इति सूत्रेण नश्यनस्वे परम चतुर्नाम नाम इति जाते अचोरहाभ्यां द्वे इति सूत्रेण विकल्पे द्वित्वे परम चतुर्णाम इति रूपं सिद्ध्यति। अस्तु एवमेव संबुद्धौ हे प्रियतत्वः हे प्रियतत्वः अत्र हे प्रियचतुर्शब्दात् संबोधने प्रथमाया एकवचन विवक्षायां सुप्रत्यये हे प्रियचतुर्षु इति जाते अम संबुद्धौ इति सूत्रेण अमागमे हे प्रियचतु अमितस्य मकार संज्ञायां हे प्रियचतु और स इति जाते। अस्तु इकोयन्ति इति सूत्रेण उकारस्य यणादेशे वकारे हे प्रियचत्वर स इति जाते हलन्याभ्यो दीर्घात् सुतिस्य वृत्तं हल इति सूत्रेण सकारस्य लोपे करवसानयोर् विसर्जनीयः इति सूत्रेण रेफस्य विसर्गः विसर्गे कृते हे प्रियतत्वाः इति रूपं सिद्ध्यति। अस्तु धन्यवादः।